कर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। नियतं सुरभारती समुपासकाः संस्कृतसेवया स्वजीवनं सर्वथा सर्वदा च परिपावयन्तः मे श्रोत्रीजनाः। संस्कृतसाप्ताहिक्याः अभिनवेऽस्मिन् अङ्के पुनरपि समक्षम् अभिनवैः विषयैः समुपस्थिता अहं निधि झाः। भवतां भवतीनां च हृदयपूर्वकं प्रणामाञ्जलिभिः पुरस्कृतानि स्वागत वाक्कुसुमानि समाविष्करोमि। आयान्तु शुभस्य शीघ्रमिति नीतिं स्मरन्तः मनोहर सुभाषित वचनेन कार्यक्रमस्य उपक्रमं प्रति प्रविशामः। सुभाषितं श्रावयति डॉक्टर रूपलाल शर्मा। यस्य कृत्यं न विद्यन्ति शीतमुष्णं भयं रतिः समृद्धिरसमृद्धिर्वा स वै पंडित उच्यते। अर्थात जिसका कार्य कभी सर्दी, गर्मी, भय, प्रेम, समृद्धि अथवा अभाव से बाधित नहीं होता, वही वास्तव में श्रेष्ठ है। शोभना प्रस्तुतिः। धन्यवादाः महोदयाय। साम्प्रतं प्रसंग प्रभागम् अनुगच्छामः। सुमधुर रसप्लावितेन वचसा सर्वान् आनन्दयति नरेन्द्र दत्त सेमवालः। अंगं हरे पुलकभूषणमाश्रयन्ती भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिल विभूतिरपाङ्गलीला। साधु आनन्दिताः अभूम। अयि मे श्रोतारः, आधुनिके अस्मिन् समाजे संस्कृत ज्ञानमिव विश्वमण्डले संघटमानानां वार्तानां ज्ञानमपि नितान्तमावश्यकमिति जानन्त्येव भवन्तः। अतः तादृशमावश्यकतां परिपूरयितुं नूतनवार्ताभिः समुपतिष्ठते सुषमा शर्मा। प्रशासनेन कृषकाणां कृते 2,70,000,000,000 परियोजनाः अभिसंस्तुताः। प्रधानमन्त्रिणा नरेन्द्र मोदिना प्रगति उपवेशने 10 राज्ययोः केन्द्रशासित प्रदेशयोः प्रचल्यमाणायाः 1,00,00,000,000 परियोजनाः समीक्षिताः। भारतीय अंतरिक्ष अनुसंधान संघटनेन इसरो इत्यनेन पुष्टिकृता यत् चन्द्रयानम् आगामि 13 तारिकां प्रक्षेपयिष्यति। राष्ट्रपतिना द्रौपदी मुर्मुः उपराष्ट्रपतिना जगदीप धनखडेन देशे विदेशेषु निवसितेभ्यः भारतीयेभ्यः ईद उल जुहा पर्वणि शुभाशिताः। देशे विदेशेषु आहत्य 8 लक्ष श्रद्धालवः जगन्नाथपुर्यां भगवतः जगन्नाथ बाहुडा यात्रायां सम्मिलिताः। गृहमन्त्रालयेनोक्तं यत् पद्म पुरस्काराणां कृते साक्षात् प्रणालिकया सितम्बर 15 दिनाङ्कं यावत् आवेदनानि समामन्त्रितानि। धन्यवादाः। इदानीं वयं ज्ञान विज्ञान निदर्शनीति अन्वर्थ संज्ञके प्रभागे प्रविशामः। इह प्रभागे कश्चित् महाजनः पंडित प्रवरः मनीषी स्वानुभवात्मकैः समुपदेशैः अस्माकं पथ प्रदर्शनम् आचरति इति प्रसिद्धमेव। अद्य वयं दैवज्ञशास्त्रे निपुणस्य जगद्गुरु रामानन्दाचार्य संस्कृत विश्वविद्यालयस्य पूर्व कुलपतिचरस्य प्रोफेसर विनोद शास्त्री महाभागस्य सान्निध्येन अस्मान् भवतश्च समुपकरिष्यामः। अस्मान् तैः सह मेलयति अस्माकं सहयोगी सुरेश चन्द्र महाभागः। नमो नमः
साप्ताहिक्याः ज्ञान विज्ञान प्रभागेऽस्मिन् सर्वेषां श्रोतृवर्याणां हार्दिकं स्वागतम्। मित्राणि, आकाशवाण्याम् अस्माभिः सह संवादाय अद्य समुपस्थिताः सन्ति जगद्गुरु रामानन्दाचार्य राजस्थान संस्कृत विश्वविद्यालयस्य पूर्व कुलपति पदासीनाः, राजस्थान संस्कृत अकादम्याः पूर्व निदेशकाः, जयपुरस्थस्य राजस्थान ज्योतिष परिषद एवं शोध संस्थानस्य महासचिवाः, ज्योतिष क्षेत्रे नैकैः राष्ट्रियान्ताराष्ट्रिय पुरस्कार ख्याति प्राप्ताः ज्योतिषाचार्याः महन्तः प्रोफेसर विनोद शास्त्री वर्याः शास्त्री महाभागानां हर्षातिरेकाभिनन्दन वचोभिः आकाशवाणी पक्षतः अहं सुरेश चन्द्र शर्मा हार्दिकम् अभिनन्दनं स्वागतं च करोमि। नमो नमः। अहमपि कार्यक्रमेऽस्मिन् समागत्य धन्योऽस्मि। मान्यवर्याः, साक्षात्कार प्रभागस्य प्रथमे चरणे प्रश्नः यत् अद्यतने वैज्ञानिके समाजे ज्योतिषशास्त्रस्य का उपयोगिता वर्तते। अस्माकं श्रोतृभ्यः ज्योतिषनाम्नः वेदाङ्गशास्त्रस्य उपयोगिता विषये कृपया ज्ञापयन्तु। षट्सु वेदाङ्गेषु अन्यतमं वर्तते शास्त्रमिदं ज्योतिषशास्त्रम्। विद्यन्ते तत्र त्रयः स्कन्धाः अस्य शास्त्रस्य: सिद्धान्त, संहिता, होरा चेति। अद्यत्वे सिद्धान्त ज्योतिषं नाम खगोल ज्योतिषम् एस्ट्रोनॉमी इति भवति। संहिता ग्रन्थेषु मुहूर्त ग्रन्थाः, वास्तुशास्त्रीय ग्रन्थाः, सामुद्रिक शास्त्रञ्च अन्तर्भवन्ति। होरा ग्रन्थेषु फलादेश सिद्धान्ताः सुतरां प्रतिपादिताः वर्तन्ते। अद्य प्रत्येकं परिवारस्य कृते, समाजस्य कृते, राष्ट्रस्य कृते, निखिलस्यापि संसारस्य कृते ज्योतिषशास्त्रमिदं महदुपकारकं वर्तते इति। जनसामान्येषु भावी फलादेश माध्यमेन ज्योतिषशास्त्रस्य विद्वन्मूर्धन्याः आत्मबल संचारं कुर्वन्ति। उच्यते खलु आशा बलवती राजन् शल्योजेष्यति पाण्डवान्। आशा एव वर्तते जीवनं, निराशा मृत्युः। तस्मात् इदं ज्योतिषशास्त्रं जनसामान्यस्य कृते जीवनं प्रयच्छति नितराम्। एकेन उदाहरणेन तथ्यमिदम् अवगन्तुं शक्नुमः वयम्। गजसिंहयोः गजः सिंहात् 10 गुणाधिकं बलवान् भवति। शरीरमपि गजस्य सिंहापेक्षया वृद्धिं प्राप्नोति, परन्तु विपिने अधिकांशतः सिंहः गजं हन्ति। यतः अस्य कारणमिदम् एव वर्तते यत् सिंहे गजात् 10 गुणाधिकं तिष्ठति आत्मबलम्, गजे च भवति न्यूनता आत्मबलस्य। अतः ज्योतिषिकाः आत्मबलं संचार्य समाजाय कमपि अभिनवं दिशानिर्देशं प्रददाति। शास्त्री महोदयाः, यथा सर्वविदितं यत् भवता विश्वस्य नैकेषु देशेषु ज्योतिषशास्त्रं, धर्मशास्त्रं, भारतीय संस्कृतिं च आलक्ष्य व्याख्यानानि नैकानि प्रदत्तानि। ज्ञातुमिच्छामः यत् तत्र भवता ज्योतिषशास्त्रस्य स्थितिः कथं दृष्टा। भवतां प्रश्नोऽयं समीचीनः, रुचिकरश्च। सम्प्रति ज्योतिषशास्त्रस्य देशान्तरेषु अपि भूयान् प्रचारः प्रसारश्च जायमानो वर्तते। अमेरिका, इंग्लैंड, जर्मनी, मॉरिशस, नीदरलैंड, ऑस्ट्रेलिया प्रभृतिषु देशेषु ज्योतिष विज्ञानस्य कक्षाः प्रचलन्ति विधिवत्। विदेशेषु, विशेषतो विकसितेषु देशेषु निवसन्तो जनाः दुःखिनः सन्ति। तेभ्यः सर्वेभ्यो जनेभ्यः सुख, समृद्धि, शांति, कल्याण शिक्षां प्रदातुं भारतीय ज्योतिष विज्ञानस्य महती भूमिका वर्तते। सुखं शान्तिञ्च कदाचिदपि जनो धनेन प्राप्तुं न शक्नोति। धनं केवलं सहायकमात्रम्। सम्पूर्ण जीवनस्य कृते वा सम्पूर्ण जीवनं यापयितुं कस्यापि जनस्य वैचारिकी शैली काचित् महत्वपूर्णा भवति। जन्मकुण्डल्याः 12 स्थानात् विचारशैल्याः ज्ञानं भवति। द्वितीय स्थानात् अभिव्यक्ति क्षमता अभिज्ञायते। भारतीय जीवन पद्धति पारिवारिक प्रथायाम् आधारिता वर्तते।
विदेशेषु जीवन पद्धतिः एकाकी जीवने आधारिता वर्तते, अतः तत्र मानसिक कष्टानि बाहुल्येन भवन्ति। ज्योतिषशास्त्रं तानि कष्टानि अनायासेन दूरीकर्तुं यतते। महोदयाः, ज्योतिषं तु पूर्णतया वैज्ञानिकं शास्त्रम्, परं वास्तुशास्त्र विषये भवतां के विचाराः? किमिदं वैज्ञानिकं? तत्र वास्तुशास्त्रस्य वैज्ञानिकपक्षमालक्ष्य अस्माकं श्रोतॄन् कृपया ज्ञापयन्तु। ज्योतिषशास्त्रेण समं वास्तुशास्त्रस्यापि प्रचलनं सम्प्रति बहु जातम् अस्ति। वास्तुशास्त्रमिदं ज्योतिषविज्ञानस्य संहिताभागस्य अंशो वर्तते। वास्तुशास्त्रं पञ्चतत्त्वेषु आधारितं पूर्णवैज्ञानिकं शास्त्रम् अस्ति। अधुना काले वास्तुशास्त्रानुसारं गृहनिर्माणम् अत्यन्तं कष्टकरं वर्तते, परन्तु वायुसम्पृक्तं प्रकाशयुक्तं च भवनमेव वास्तुशास्त्रसम्मतं भवति। वास्तुशास्त्रे तु शौचालयः स्नानगृहं च समष्टितया निर्मातुम् अशक्यं वर्तते। गृहस्य ब्रह्मस्थानम् अर्थात् गृहस्य मध्यभागः यं चौक इति नाम्ना प्रोच्यते अभिधानं स्यात्, परन्तु अधुना यानि भवनानि निर्मीयन्ते तत्र ब्रह्मस्थानम् अवगुण्ठितं भवति। अतो यदा मूलभूता एव सिद्धान्ताः वास्तुशास्त्रानुगुणाः न पाल्यन्ते तदा अधिकांशेषु गृहेषु शान्तिः न तिष्ठति। सोशल मीडिया तथा अपूर्ण ज्ञानयुतानि वास्तुशास्त्र पुस्तकानि भ्रमजनकानि सन्ति। यही सर्वत्रापि इतोप्यधिका अशान्तिः वर्धते। वस्तुस्थितिरेव वास्तुशास्त्रम्, नेचुरल पोजिशन। अतः सरलम सरसम अनायासम सुखदम जीवनं जीवितुं यापयितुं मूलभूत वास्तु सिद्धान्तानां पालनम् अवश्यम् अस्माभिः करणीयम्। ये नकारात्मक भ्रम विस्तारकाः सन्ति तेभ्यो वञ्चकेभ्यः सर्वथा पृथक् एव अस्माभिः भाव्यम्, तदा शान्तिरेव शान्तिः स्थास्यति। शास्त्री महाभागाः, ज्योतिषशास्त्र विषये भवता ख्यापितैः वचनैः अस्माकं श्रोतारः लाभान्विताः, अनुरञ्जिताः, धन्याः। एतस्मै संवादाय भवता स्वीयः बहुमूल्य समयः कल्पितः, तदर्थम् आकाशवाणी पक्षतः पौनः पुन्येन हार्दाः धन्यवादाः, सादरं प्रणामाः, नमो नमः। सर्वेभ्यः श्रोतृभ्यः बहु धन्यवादाः। जयतु भारतम्, जयतु संस्कृतम्। अहो, विद्वद्वाणीम् अवधार्य आनन्दिताः स्मः। विदुषे स्वामूल्य समय प्रदानाय धन्यवादाः। अधुना वयं संस्कृत दिग्दर्शन प्रभागं सम्प्राप्ताः वर्तामहे। विश्व भाषा संस्कृतस्य सेवा सकलस्यापि विश्वस्य परमं कर्तव्यं विद्यते इति सकलमपि प्रपञ्चं संस्कृत सेवार्थं प्रोत्साहितुं प्रवर्तयितुं च अस्माभिः संस्कृतानुरागिभिः समाचरितानि कृत्यानि दृष्टान्तरूपेण परेषाम् उपकारायत्र प्रस्तूयन्ते। तदिदं प्रकाशयामि। जून मासस्य 20 दिनाङ्के देहली प्रान्तस्य पश्चिमी विभागेन आयोजितस्य आवासीय प्रबोधन वर्गस्य समारोपः जून मासस्य 28 दिनाङ्के आनन्दाश्रमे जातः। अस्य वर्गस्य उद्घाटनं ख्यातिप्राप्तैः परमपूज्यैः सुधांशु महाराजवर्यैः स्वाशीर्वचोर्भिः कृतम्। समारोप कार्यक्रमे परमपूज्यानां सुधांशु महाराजवर्याणां संस्कृत भारत्याः अखिल भारत उपाध्यक्षाणां श्रीनिवास वरखेड़ी महोदयानां राष्ट्रिय स्वयं सेवक संघस्य पश्चिमी विभाग कार्यवाह रुद्रपाल महोदयानां च उपस्थितिः आसीत्। वर्गपालक रूपेण देहली प्रान्तस्य प्रान्त संघटन मन्त्री श्रीमान् विवेक कौशिकः, वर्ग व्यवस्था प्रमुखः श्रीमान् अनूपः, वर्ग प्रशिक्षण प्रमुखः श्रीमान् मनीष मिश्रः च आसन्। संस्कृत भारती देहली प्रान्तस्य लक्ष्यमस्ति यत् देहली स्थाने यानि गुरुकुलानि सन्ति तत्रत्याः छात्राः संस्कृतेन सम्भाषणं कुर्युः। अतः परं बालानामपि संस्कृत भाषायां रुचेः ज्ञानस्य च संवर्धनाय बालमनोहारिभिः कथाभिः उपस्थिता विद्यते साधना शर्मा। बालः, अद्य अहं पुनः एकां
कथां स्वीकृत्य भवतां समक्षे उपस्थिता अस्मि। कथायाः शीर्षकः अस्ति द्राक्षाफलानि आम्लानि। एकः लोमशः आसीत्। सः एकदा आहारार्थं वने भ्रमति स्म। एकत्र सा द्राक्षालतां पश्यति। लतायाम् अनेकानि द्राक्षाफलानि आसन्। तानि सर्वाणि पक्वानि आसन्। लोमशः अचिन्तयत्, अद्य मम द्राक्षाफलानां भोजनम्। द्राक्षां लब्धुं सः उपरि उत्पतति, किन्तु द्राक्षाफलानि न प्राप्नोति। लोमशः पुनः उत्पतति, तथापि न प्राप्नोति। सः पुनः उत्पतति, तथापि फलानि न प्राप्नोति। इदानीं लोमशः कुपितः भवति। सः तानि द्राक्षाफलानि दूषयति। सा वदति, द्राक्षाफलानि आम्लानि। अनन्तरं सः स्वमार्गं गच्छति। मधुरमाचरणम् अवश्यमेव बालाः सन्तुष्टाः भवेयुः इति विश्वसिमि। इदानीं संस्कृतजनन्याः सेवार्थं भाषाज्ञानमेव प्राथमिकं सोपानमिति विचिन्त्य कैश्चित् भाषानुवादैः अत्र स्वम् उपस्थापयति मुदिता वेतालः। प्रथमं वाक्यमस्ति, अस्माकं संविधानेन अस्मभ्यं 6 मौलिकाधिकाराः प्रदत्ताः। पहला वाक्य है, हमारे संविधान ने हमें 6 मौलिक अधिकार दिए हैं। गुजराती में आपना બંધારણે આપણને 6 मूलभूत अधिकारो आप्या छे। द्वितीयं वाक्यमस्ति, संविधानस्य तृतीये भागे 12तः 35 पर्यन्तानुच्छेदाः मौलिक अधिकार संबद्धाः सन्ति। दूसरा वाक्य है, संविधान के भाग 3 में 12 से 35 अनुच्छेद मौलिक अधिकारों से संबंधित है। गुजराती में બંધારણના ભાગ 3 માં કલબારથી 35 મૂળભૂત અધિકારો સાથે વ્યવહાર કરે છે। તૃતીયં વાક્યમસ્તિ, મૌલિકાધિકારાः संयुक्त राज्य अमेरिकायाः संविधानात् स्वीकृताः। तीसरा वाक्य है, मौलिक अधिकारों को संयुक्त राज्य अमेरिका के संविधान से लिया गया है। गुजराती में संयुक्त राज्य ओफा अमेरिकाना બંધારણમાંથી मूलभूत अधिकारो लेवामां આવ્યા છે। चतुर्थं वाक्यमस्ति, मौलिकाधिकाराः समाजं प्रशासनं च व्यक्तिगत स्वतंत्रतायाः अतिक्रमणात् वारयन्ति। चौथा वाक्य है, मौलिक अधिकार समाज या सरकार द्वारा व्यक्तिगत स्वतंत्रता का अतिक्रमण करने से रोकते हैं। गुजराती में मूलभूत अधिकारो समाज अथवा सरकारा द्वारा व्यक्तिगत स्वतंत्रताना अतिक्रमणने अटकावे छे। पंचमं वाक्यमस्ति, मौलिकाधिकारैः साकम् अस्माकं मौलिक कर्तव्यानि अपि सन्ति। पांचवा वाक्य है, मौलिक अधिकारों के साथ हमारे मौलिक कर्तव्य भी हैं। गुजराती में मूलभूत अधिकारोनी साथे आपणी मूलभूत फरजो पण छे। धन्यवादाः। ऐ अन्वीक्षणपराः बान्धवाः, इदानीम् आन्वीक्षिकी प्रभागे अस्मिन् सप्ताहे घटितानां घटनानाम् उल्लेखः क्रियते। भवतां संस्मरणाय श्रूयन्ताम्। जून मासस्य 21तमे दिनाङ्के योग दिवसः विश्वस्मिन्नपि विश्वे आचर्यते। दिवसोऽयं न केवलं शारीरिकं विकासं करोति, अपितु मानसिकं विकासमपि विदधाति। जून मासस्य 28 दिनाङ्के अस्माकं देशस्य पूर्व प्रधानमन्त्रिणः PV नरसिंहराव महाभागस्य जन्मदिवसः आसीत्। एषः भारतदेशस्य 9म प्रधानमन्त्रित्वेन कार्यं कृतवान्। प्रियतमाः श्रोतृवृन्दाः, अद्यतनोऽयं कार्यक्रमः उपसंहारस्य सोपाने सम्प्राप्तः विद्यते। अस्य कार्यक्रमस्य विषये भवतां भवतीनां च अभिप्रायः अस्माकं प्रोत्साहको भवति। अतः sanskritsaaptahiki@gmail.com सङ्केते स्वाभिप्रायं प्रकट्य अस्मान् उपकुर्वन्तु इति गदन्ती
पुनः नूतनाङ्के नूतनांशैः मेलनं विज्ञापयति पुनरपि धन्यता कुसुमानि निवेदयति अहं भवतां निधि झा विरमामि। जयतु संस्कृतं, जयतु भारतम्।